भारतस्य किञ्चित् नवयुगस्य आरम्भः जातः अस्ति इति वयं सर्वत्र द्रष्टुं शक्नुमः। तादृशं वातावरणं वयं द्रष्टुं शक्नुमः। अस्मिन् सन्दर्भे वयं संस्कृतं पठामः इति बहु महत्त्वपूर्णमस्ति। किञ्चित् अन्ये म्यूट् कुर्वन्तु इति मम निवेदनम्। विशेषतया विनय इति दृश्यते। कृपया सर्वे म्यूट् कुर्वन्तु। जनाः पृच्छन्ति, एतावत् कालपर्यन्तं पृष्टवन्तः संस्कृतमिति वयं वदामः। संस्कृतमिति कालकृतमस्ति। तस्य इदानीन्तनकाले का आवश्यकता अस्ति? संस्कृतमिति वदामः चेत् भिन्नभिन्न आरोपाः अपि भवन्ति स्म। तद् केवलं कुत्रचित् केन्द्रितभाषा अथवा आधुनिककाले तस्य भाषायाः किम् एवम् इदानीं तस्य आवश्यकता अस्ति इत्यादि इत्यादि भिन्नविषयेषु तत्र चर्चाः प्रचलति स्म। परन्तु वयं जानीमः, इदानीं सः कालः परिवर्तितः। इदानीं सः प्रश्नः एव न आया। एतत् द्रष्टुं शक्नुमः, आधुनिककाले केषुचित् विषयेषु भारते महत्त्वपूर्णचर्चा चलति। तद्भवन्तः सर्वे जानन्ति, कारणम् अत्र ये उपविष्टाः ते सर्वेपि इदानीन्तनवार्तापत्रिकाः अथवा मीडिया सर्वं पश्यन्तः सन्ति। द्वित्राः विषयाः भारते चर्चायां सन्ति। संस्कृतं किमर्थं, संस्कृतपठनस्य का आवश्यकता इत्यादि महत्त्वपूर्णाः प्रश्नाः पूर्वम् आसन्। तस्य उत्तराणि इदानीं स्वयमेव तत्र आगच्छन्त्यः सन्ति। वयं पश्यामः, चर्चायां राष्ट्रियशिक्षानीति इति एका चर्चा चलति समग्रे भारते। विकसितभारतम् इति चर्चा चलति समग्रे भारते। भारतीयज्ञानपरम्परा इति विषये चर्चा चलति। भारतीयभाषाणां संरक्षणं, भारतीयभाषाणां प्रयोगः, भारतीयभाषाणां विकासः इति चर्चा भवति। तर्हि आहत्य एक चतुष्कोणकेन्द्रितचर्चाः समग्रे भारते चलति। शिक्षानीति, भारतीयज्ञानपरम्परा, विकसितभारतम्, अनन्तरं भारतीयभाषारक्षणम् इति चलति। एतत् परस्परं सम्बन्धितविषयाः सन्ति। एतावत् कालपर्यन्तम् एतादृशाः चर्चाः कुत्रापि नासन्। केवलं अहं वदामि, यदा मम अध्ययनकाले वा तदनन्तरकाले वा कुत्रापि भारतीयज्ञानपरम्परा इति विषये राष्ट्रकेन्द्रितचर्चाः तु कदापि नासन्। भारतीयज्ञानपरम्परा इति शब्दः एव प्रचारे नासीत्। भवन्तः जानन्तु, इंडियन नॉलेज सिस्टम इति केवलं संस्कृतज्ञानां मध्ये वयं वदामः, आडम्बरमात्रं संस्कृते सर्वमस्ति, संस्कृते भौतिकशास्त्रमस्ति, संस्कृते तदस्ति, संस्कृते तदस्ति इति संस्कृतजनाः वदन्ति स्म। तत्तु अन्येन शृण्वन्ति स्म। एते संस्कृतजनाः आडम्बरमात्रं किमपि प्रौढिमात्रं कथयति इति। तत्र किमस्ति, संस्कृतज्ञानामपि कश्चन दोषः आसीत्। ते अपि तत्र कुत्रचित् यत्किमपि वदति स्म, तत्र निराधारकथनं भवति स्म। निराधारकथनेन कोऽपि न स्वीकरोति। तेन एवं वदति स्म, यदा विमानम् अस्माभिः कृतं, यदा पश्यतु रावणः पुष्पकविमानेन आगतवान् इत्यादि इत्यादि कथयन्ति स्म। विषयः सः नास्ति। विषयः विज्ञानस्य मूलतन्तु, विज्ञानरहस्यं तद् वैज्ञानिकैः भारते कथम् आसीत् इति वस्तुतः गत 10-15 वर्षेभ्यः तत् चलति स्म।
भारतस्य विभिन्नासु संस्थासु। तदा ज्ञातं भारते भारतस्य विज्ञानपरम्परा बहु सम्पन्ना समृद्धा आसीत् इति वयं ज्ञातवन्तः। तस्य आधारेण राष्ट्रीय शिक्षा नीति संरक्षण काले नीति निर्माण काले नीति विशारदैः तद् एतत् ज्ञातवन्तः वस्तुतः इदानीम् अग्रिमकाले सस्टेनेबल इति एकः शब्दः भवन्तः जानन्ति। सस्टेनेबल इति वदति अर्थात् राष्ट्रस्य परिस्थिति अनुकूलं राष्ट्रस्य सांस्कृतिक वातावरणानुकूलं राष्ट्रस्य जीवनशैली अनुसारं तत्रत्य विकासः भवेत्। भिन्नप्रदेशे भिन्नप्रदेशात् आनीय वयं किमपि न स्थापयितुं शक्नुमः। यदा उदाहरणाय एकः पक्षिविशेषः अस्ति, तद् कस्मिंश्चित् विशेषवातावरणे जीवितुं शक्नोति, तं ततः स्वीकृत्य अन्यत्र स्थापयति चेत् कदाचित् तस्य सा मृता भवेत् अथवा तेन कोऽपि लाभः न भवेत्। वृक्षाः सन्ति एवं एकैकस्य राष्ट्रस्य एकैकस्य प्रदेशस्य स्वस्वसंस्कृतिः भवति, स्वस्वज्ञानपरम्परा भवति, तत्संस्कृत्यनुसारं तत्रत्य वातावरणानुसारं भवति। भारतस्य एषा परम्परा सुशक्ता आसीत् इति कृत्वा नीतिनिर्माणे इदानीं भारतीयज्ञानपरम्परा इति विषयः आगतः। भाषारक्षणविषयेपि चर्चा आगता। एतावत्पर्यन्तं भाषायाः विषये कस्मिन्नपि क्षेत्रे चर्चा न आसीत्, विपरीतचर्चा अपि आसीत्। दशवर्षेभ्यः पूर्वपर्यन्तं सिलेबस् मध्ये भाषायाः का आवश्यकता इत्यपि चर्चा चलति स्म। कारण भाषा तु स्वयमेव पठति खलु गृहेषु मातृभाषा इत्यादिकं, पुनः किमर्थम् एतत् इत्यपि आसीत्। परन्तु कालः परिवर्तितः। इदानीं भारतीयज्ञानपरम्परा इति विषयः आगतः। भवन्तः जानन्तु संस्कृतं यदि न तर्हि कुत्र भारतीयज्ञानपरम्परा अस्ति? अर्थात् भारतीयज्ञानपरम्परा माइनस् संस्कृतं किम्? वस्तुतः किमपि न अवशिष्यते। इत्युक्ते संस्कृतस्य महत्त्वं भाषारूपेण स्वयमेव आगतम्। इदानीं स्वयमेव अत्र आगतम्। अर्थात् बलेन वा तथा नास्ति। कारण भारतीयज्ञानपरम्परायाः चर्चा यदा भवति तर्हि तस्मिन् स्वयमेव एतद् आगच्छति इति वयं द्रष्टुं शक्नुमः। तर्हि कुत्रापि वा भवतु, यत्र कुत्रापि वा भवतु, भारतीयज्ञानपरम्परायाः अध्ययन अध्यापनं यत्र भवति तस्य विषये चिन्तनं भवति, संशोधनं भवति, तत्र संस्कृतज्ञानं महत्त्वपूर्णं योगदानं भवेत्। इति संस्कृतज्ञानं भारते इदानीम् अत्यन्तं महत्त्वपूर्ण भूमिका वर्तते। तेन किमस्ति, पूर्वं संस्कृतं केवलं ये संस्कृतं भाषारूपेण पठितुम् इच्छन्ति, शिक्षकाः पठन्ति, तादृशजनाः पठन्ति, तैरेव पठनीयं, ते एव पठन्ति स्म। इदानीं तथा नास्ति। कारणम् अस्माकं ज्ञानपरम्परा इति भाषाकेन्द्रितं केवलं नास्ति खलु, तत्र विज्ञानमस्ति, समाजविज्ञानमस्ति, अर्थशास्त्रमस्ति, वास्तुशास्त्रमस्ति, तत्र सर्वविधक्षेत्रेषु अस्माकं ज्ञानपरम्परा अस्ति, अस्माकं ग्रन्थावली अस्ति। तर्हि मम दृष्टिः इदानीं कथं भवति इत्युक्ते, इदानीं सर्वविश्वविद्यालयेषु सर्वस्थानेषु सर्वैः संस्कृतं पठनीयं भवति। तथैव तेषां विषये भारतस्य का परम्परा अस्ति इति ते अवगन्तुं शक्नुवन्ति। अन्यथा किं भवति? अन्यथा ते संस्कृतं न जानन्ति, यदा समाजशास्त्रं जानन्ति, परन्तु संस्कृतं न जानाति। तर्हि संस्कृते रिसीव्ड् नालेज् इति एकं पदमस्ति, वयं जानीमः, प्रचारे अस्ति, प्राप्तज्ञानम् इति अस्ति। यदि भारते परम्परया यत् प्राप्तज्ञानं संस्कृतभाषया लिखितं वर्तते, तत् प्राप्तज्ञानं यदि वयं न जानीमः तर्हि ततः अग्रे वयं कथं गन्तुं शक्नुमः? उदाहरणाय यदा आयुर्वेदविषयः अस्ति, आयुर्वेदवैद्येषु कति प्रतिशतं वैद्याः संस्कृतभाषां जानन्ति? आयुर्वेदं तु मूलतः संस्कृतविषयः, संस्कृतभाषायां रचिताः ग्रन्थाः एव भवन्ति। तत्र आयुर्वेदवैद्याः संस्कृते रचितानां ग्रन्थानाम् आङ्ग्लानुवादेन वा, हिन्दी अनुवादेन वा, प्रादेशिकमाध्यमेन अनुवादेन वा तदा
स्वीकृत्य पठन्ति ते शुश्रुतस्य वा चरकस्य वा कस्यापि वा एकमपि श्लोकं स्वयं पठित्वा स्वयं अवगन्तुं न शक्नुवन्ति एकः वा द्वौ वा कुत्रचित् कदाचित् अपवादरूपेण भवेत् इति न अहं त्यजामि परन्तु अहं सामान्यं वदामि कारणं तत्र MBBS परीक्षा निमित्तं नीट परीक्षा ददाति तत्र एकैकस्य एकैक ग्रेडिंग भवति तद् ग्रेडिंग अनुसारं BAMS किमपि प्राप्य आगच्छन्ति इत्युक्ते सर्वेपि MBBS कर्तुम् इच्छन्ति परन्तु सर्वेषां तत् न प्राप्नोति इति कृत्वा केचन बलेन BAMS मध्ये प्रविष्टाः भवन्ति वयं भारतसर्वकारः तेभ्यः धनं सर्वव्यवस्था सर्वं कृत्वा तान् वैद्यान् कुर्मः बहुषु प्रान्तेषु अहं दुःखेन वदामि तत् समाप्यते अलोपति प्राक्टिस् कुर्वन्ति अहं पृष्टवान् BAMS डिग्री भवति परन्तु प्राक्टिस् अलोपति औषधानि ददाति तत्र पश्यतु भवन्तः यदि वयं प्राप्तज्ञानमेव पूर्णं वयं न जानीमः तर्हि वयं वदामः भारते सर्वत्र बहवः पाण्डुलिपयः ग्रन्थाः इदानीमपि भिन्नभिन्नविषयेषु तत्र इदानीमपि अपठिताः सन्ति इति वदन्ति यदि आयुर्वेदस्य नवीनः कश्चन ग्रन्थः पुरातनः कश्चन ग्रन्थः इदानीं पर्यन्तं तस्य सम्पादनं वा अध्ययनं वा न जातम् इति भवन्तः चिन्तयन्तु तर्हि कस्यचित् आयुर्वेदवैद्यस्य समीपं वयं तत् दद्मः हे भवान् कृपया एतस्मिन् विषये अग्रे प्राप्तं किमस्ति अस्माकं भारते इति अध्ययनं कृत्वा वदतु यः संस्कृतं न जानाति सः किं करिष्यति सः कथं तत् पठति इत्युक्ते मम पायिण्ट् अस्ति रिसीव्ड नॉलेज इति प्राप्तज्ञानस्य ज्ञान अभावेन वस्तुतः अस्माकं भारतीय ज्ञानपरम्परायां वयम् अग्रे संशोधनं कर्तुं न शक्नुमः इति किं वदामः एक स्थगनात्मक अवस्थायां वयं स्मः तत्र एवम् एतदेकम् उदाहरणं तत्र बहवः भारतीयाः विषयाः एतादृशाः असंस्कृतजनाः हैंडल कुर्वन्ति इति कृत्वा तत्र अग्रे संशोधनं न भवति कदाचित् तत् एवमेव चलति न चलति उदाहरणाय अहं वदामि योगा इति विषयः ये योगा प्राक्टिस् कारयन्ति तेषु कति जनाः योगशास्त्रं संस्कृतमाध्यमेन जानन्ति ते हस्तपादचालनं जानन्ति एक्सर्सैस् कारयन्ति जिम्नास्टिक्स् कारयन्ति जिम् स्थापयन्ति जिम् सञ्चालनं किं योगशास्त्रं नाम जिम् सञ्चालनं वा तथा नास्ति तत्रापि एवम् उदाहरणाय बहुषु केन्द्रेषु एवमेव भवति अहं बहुषु दृष्टवान् वास्तुशास्त्रम् आधुनिककाले अत्यन्तम् उपयोगी सर्वत्र चलति वास्तु अनुसारं निर्मितं भवनं भवतः भवने दोषपरिहाराय वास्तुशास्त्रविषयः किं वास्तुशास्त्रज्ञः जानाति सः संस्कृतं जानाति कुत्रचित् विश्वविद्यालये अन्यया भाषया एक डिप्लोमा स्वीकरोति अनन्तरम् एक बोर्ड स्थापयति एतस्मात् विश्वविद्यालयात् अहम् एतस्मिन् विषये डिप्लोमा स्वीकृतवान् अस्मि मम समीपम् आगच्छतु भवतः आजीवनस्य कष्टकालस्य परिहारः मया दीयते इति उच्यते तर्हि एवं बहुषु क्षेत्रेषु एतादृश कुत्रचित् अति व्यभिचारः चलति इत्युक्ते ये न जानन्ति ये कस्टमर्स् ते अपि न जानन्ति ये उपविशन्ति ते अपि न जानन्ति तर्हि तेन कारणेन ज्ञानपरम्परा अस्माकं लुप्ता भवति स्थगिता भवति अग्रे न गच्छति तस्मात् मम कथनस्य आशयः एषः अस्ति अर्थात् सर्वैः तत्र संस्कृतं भाषारूपेण केवलं प्रतिदिनं सर्वत्र संस्कृतं कंपल्सरी भवेत् उपयोगाय अस्माकं परन्तु तथा एव यत् अस्ति तद् अग्रे गच्छति कन्वर्ट् कृत्वा पेटेण्ट् स्वीकर्तुं इकनामिक् वाल्यू भवति प्राप्त तद् परिवर्तनं कर्तुं शक्नुमः एतदेव
पॉइंट बोधः पुरतः स्थापयामि। तत्र शिक्षानीतौ चतुर्थाध्याये सप्तदशखण्डिका भवति। तत्र उच्यते, तद् हिंदी भाषायाम् अस्ति, अहं तत् पठामि। भारत की शास्त्रीय भाषाओं और साहित्य के महत्व, प्रासंगिकता और सुंदरता को भी नजरअंदाज नहीं किया जा सकता है। संस्कृत संविधान की 8वीं अनुसूची में वर्णित एक महत्वपूर्ण आधुनिक भाषा होते हुए भी इसका शास्त्रीय साहित्य इतना विशाल है कि सारे लैटिन और ग्रीक साहित्य को भी यदि मिलाकर इसकी तुलना की जाए तो भी इसकी बराबरी नहीं कर सकता। कौन सा शिक्षा नीति में अभी तक इतने बड़ा गंभीर वाक्य लिखने का हिम्मत भारत में हुआ है, ये आप देख लीजिए। बहुत चिंतयतु एतदेव वस्तुतः अभिमानस्य संस्कृतज्ञानं गौरवस्य विषयः। एतावत्पर्यन्तं भवन्तः याः नीतयः जाताः अत्र एतादृश स्ट्रांग एकं वाक्यं भवन्तः दर्शयितुं शक्नुवन्ति वा? अफिशियल् रेकॉर्ड मध्ये वयं भाषणेषु कथयामः तद्भिन्नं। पश्यतु अग्रे शृणोतु। एतदस्ति संस्कृत साहित्य में एतद् अत्यन्तं महत्वपूर्णम्। अहम् उक्तवान् संस्कृतस्य आधुनिककाले किं माहात्म्यं वर्तते। संस्कृत साहित्य में गणित, दर्शन, व्याकरण, संगीत, राजनीति, चिकित्सा, वास्तुकला, धातु विज्ञान, नाटक, कविता, कहानी और बहुत कुछ, जिन्हें संस्कृत ज्ञान प्रणालियों के रूप में जाना जाता है। मैंने यही भारतीय ज्ञान परंपरा तो बता रहे हैं कि विशाल खजाने हैं, इसका विशाल खजाने हैं। इन सबको विभिन्न धर्मों के लोगों के साथ साथ गैर धार्मिक लोगों और जीवन के सभी क्षेत्रों और सामाजिक आर्थिक पृष्ठभूमि के लोगों द्वारा हजारों वर्षों में लिखा गया है। हजारों वर्षों में ये लिखा गया है। इस प्रकार संस्कृत को त्रिभाषा के मुख्य विकल्प के साथ स्कूल और उच्चतर शिक्षा के सभी स्तरों पर छात्रों के लिए एक महत्वपूर्ण समृद्ध विकल्प के रूप में पेश किया जाएगा। एतत् शिक्षा नीति का तदेव अहम् उक्तवान् अद्य एतत् महत्वपूर्णमस्ति। शिक्षा नीतौ एतदहं केवलम् उदाहरणमात्रम् उक्तवान्। शिक्षा तत्र राष्ट्रीय शिक्षा नीतौ अपि कला अनन्तरं भारतीय भाषाओं कला और संस्कृति वर्धन इत्यपि एक विभागः तत्र दत्तः। तत्रापि संस्कृतस्य अत्यन्तं महत्वपूर्ण उल्लेखाः तत्रापि कृताः। अस्माकं संस्कृतेः रक्षणार्थम्, अस्माकं कलानां रक्षणार्थं, भारतीय भाषाणां रक्षणार्थं संस्कृतम् आवश्यकम्। यदि संस्कृतं माइनस् कुर्वन्ति तर्हि भारतीय भाषाः इतर भाषाः दरिद्राः भवन्ति। शून्यं भवति, शून्यं नकारात्मकं गच्छति। संस्कृतं नास्ति चेत् कथं भवति? भाषायाः सौन्दर्यं प्रादेशिकभाषायां वा नेशनल लैंग्वेजेस् वा तत्र शेड्यूल्ड लैंग्वेजेस् मध्ये वा हिंदी भाषा उदाहरणार्थं यदा भवन्तः पश्यन्तु हिंदी भाषायां संस्कृतशब्दाः यदि निष्कासयामः वयम्, अहं हिंदी भाषायां कथं वक्तुं शक्नोमि एतावत्? कारणम् अहं संस्कृतज्ञः, मम मातृभाषा हिंदी नास्ति। अहं हिंदी भाषायां सम्यक् वक्तुं शक्नोमि। किमर्थम्? अहं मूलतः केरळीयः। तस्य कारणमस्ति पदसम्पत्ति संस्कृतस्य। तर्हि सर्वासामपि भाषाणां समृद्धिरक्षणाय संस्कृतं सर्वत्र पठनीयं भवति। संस्कृतं यदि पठन्ति तेन त्रिभाषासूत्रे यदि मातृभाषा इति वदति अग्रे, अग्रे मातृभाषा न पठति चेदपि चलति इति मम कथनं। संस्कृतं पर्याप्तं, कारण संस्कृतेन स्वयमेव मातृभाषायाः स्वयमेव सौन्दर्यं वर्धेत, तत्र संशयः नास्ति। यत् दक्षिणभारते कुत्रचित् तमिळुनाडुराज्ये इत्यात्रेषु संस्कृतं न पठनीयं, संस्कृतम् एतदस्ति अस्माकं कृते न आवश्यकम् इति ये कथ्यमानाः सन्ति ते अपि संस्कृतनामधारिणः भवन्ति। संस्कृतनाम स्थापयित्वा ते संस्कृतविरुद्धं कथयन्ति इति। यदा उदाहरणं पूर्वमेकं नेता आसीत्, सः इदानीं नास्ति, करुणानिधि इति
इति तमिळ्नाडु मध्ये DMK इति भवन्तः जानन्ति, करुणानिधि। सः संस्कृतविरुद्धं सर्वदा कथयति स्म। तस्य नाम एव अस्ति स्वयं करुणानिधि इति। तर्हि पश्यतु, एतदेव दौर्भाग्यमस्ति, स्वयं संस्कृतनाम स्थापयित्वा एवमेव संस्कृतविरुद्धं कथ्यमानाः सन्ति। तर्हि मम कथनक्षणाय भाषाणां भारतीय ज्ञान परंपरायाः इतोपि प्राप्तज्ञानात् अग्रे संशोधनाय एवं सर्वेषु क्षेत्रेषु वस्तुतः इदानीम् अग्रिमे काले वस्तुतः संस्कृतस्य अध्ययनं तु आवश्यकमेव भवति, तत्र संशयः एव नास्ति। तत्र केवलं पूर्वकाले इव जनानाम् एक चिन्तनमस्ति, एतद् एजुकेशन् इति संस्कृताध्ययनम् इति केवलं जाब् ओरियेण्टेड् न भवति। संस्कृतमिति तत् किमस्ति, जनाः पृच्छन्ति संस्कृतं पठन्ति चेत् किम् उद्योगं प्राप्नुवन्ति। संस्कृतं मुख्यतः पठन्ति चेत् उद्योगं प्राप्नुवन्ति, तद् तेषां यदा शिक्षकरूपेण अथवा प्रोफेसर् रूपेण भिन्न क्षेत्रेषु बहु अवसराः सन्ति। तत्तु वक्तुम् एकघण्टा मम आवश्यकं, तस्मिन् विषये अहम् इदानीं न चर्चां करोमि। सर्वत्र यदा रेडियो अनौन्सर् तः आरभ्य माध्यमकार्येषु वा भवतु, सर्वत्र बहुत्र स्कोप् अस्ति, तद्भिन्नं। मम विषये अहम् अण्डर्लैन् कृत्वा वदामि, सर्वैः संस्कृतं पठनीयम् अडिशनलि, तदेव सर्वविषयेषु संशोधनं भवेत्, संस्कृताधारित संशोधनम्, अन्यथा न भवति। तत् केवलं केचन पठन्ति केचन न पठन्ति इति न भवति। यदा इदानीं तस्य कारणमपि अहं वदामि। बेङ्गलूरु मध्ये केभ्यश्चित् वर्षेभ्यः पूर्वम् एक वर्क्शाप् आयोजितं। तद् वर्क्शाप् मध्ये विषयः आयुर्वेद तालग्रन्थानाम् अध्ययनम् आसीत्। किञ्चित् एक आयुर्वेदस्य पाण्डुलिपि तदानीतम्। केचन वैद्याः उपविष्टाः, केचन संस्कृतज्ञाः, इतोपि तृतीयः कश्चन गणः केचन लिपिविद्वांसः, लिपिविषये तज्ञाः। कारण पाण्डुलिपि मध्ये तत्र यद् लिखितमस्ति तद् अवगन्तुं तत्र विशेषतया तत्र लिपिसम्बन्धी येषां ज्ञानमस्ति तेषाम् अपेक्षा भवति। कारण तद् सामान्यतः पठितुं किञ्चित् कष्टं भवति। पुरातन काश्चन लिपयः सन्ति, तद् इदानीं केऽपि न जानन्ति। यदा भवन्तः अपि कदाचित् जीवने न श्रुतवन्तः स्युः, दक्षिणभारतेषु वट्टेळुत्, कोलेळुत् इत्यादि लिपयः सन्ति। भवन्तः देवनागरी जानन्ति अथवा ओडिया लिपि जानन्ति, यद् जानन्ति, परन्तु पुरातनकाले बह्व्यः तादृशलिपयः आसन्, तद् इदानीं जनाः न जानन्ति। तर्हि एवं गणत्रयम् अभवत् तत्र, लिपिविद्वांसः, भाषाविद्वांसः, वैद्याः। एते दिनचतुष्टयम् उपविश्य एकस्य ग्रन्थस्य कश्चन भागः तत् विवरणं कृतवन्तः। तर्हि भवन्तः पश्यन्तु, एते गणाः दिनत्रयम् उपविश्य एवं किञ्चित् अंशस्य किञ्चित् कृतं चेत् भारतस्य या समग्र पाण्डुलिपिसमूहः अस्ति भारते, तस्य कदा भवति एतस्य विवरणं वा लेखनं वा ट्रान्स्लेशन् वा भवेत्। बहु किं वदति, इंग्लिश् भाषायाम् एकः शब्दः अस्ति हर्कुलियन् टास्क् इति। संस्कृते तस्य एवमस्ति, भगीरथप्रयत्नः इति, अर्थात् महान् प्रयत्नः तत्र करणीयः भवति। तर्हि तदेव वस्तुतः भारतीयज्ञानपरम्परायाः रक्षणं भवति इत्यत्र संशयः नास्ति। कारणम् एषा परम्परा रक्षिता भवेत् इति अस्ति, अस्माभिः संस्कृतं पठनीयं भवति। एतदेव किमर्थं संस्कृतं पठनीयम् इत्यस्य उत्तरम् एतदेव अस्ति। भारते सहस्रेभ्यः वर्षेभ्यः प्राप्तस्य ज्ञानस्य पुनरुन्नयनाय, प्राप्तस्य ज्ञानस्य पुनःसम्प्रेषणाय, प्राप्तस्य ज्ञानस्य विश्वप्रसाराय वस्तुतः संस्कृतं पठनीयम् इति मम उत्तरं तत्र। तेन उद्योगः अपि भवति, सर्वं भवति, तत्र कापि समस्या नास्ति। पुनः द्वितीयः अंशः, पाठनक्षेत्रे इदानीं मम महान् आनन्दः, कारणं भवतां कक्षा सद्यस्का माध्यमेन चलति। तत्र आरम्भतः संस्कृतमाध्यमेन चलति, तदेकं महत्त्वपूर्णमस्ति। गत 300 वर्षेभ्यः संस्कृतं
संस्कृतमाध्यमेन पाठनम् इति तु पूर्णरूपेण स्थगितमस्ति। तत्र केनापि कारणेन तस्य स्थगनं जातमस्ति। किमर्थम् एवं जातमिति भवन्तः जानन्तु। अहं भवतां पुरतः एकम् उदाहरणं वदामि। यदा अस्माकं स्वतन्त्रतायाः अनन्तरं सर्वत्र नीतिनिर्माणं जातम्। स्वतन्त्रतायाः अनन्तरं नीतिनिर्माणं जातम्। अस्माकं त्वचा कीदृशः भवेत्, अस्माकं राष्ट्रस्य भिन्नभिन्न प्रशासनस्य नियमाः के भवेयुः, एवं शिक्षानीतिः अपि अभवत्। भवन्तः आश्चर्यम् अनुभवन्ति। शिक्षानीतौ स्वतन्त्रभारतस्य आरम्भे शिक्षानीतौ तत्र चत्वारः बिन्दवः चर्चिताः सन्ति। चत्वारः बिन्दवः चर्चिताः। एतस्य आधारेण भारतस्य शिक्षानीतिः भवति। तत्र एकमस्ति यूरोपीय पद्धति अपनाते हुए अंग्रेजी में शिक्षा दिया जाए। पॉइंट 1 इत्युक्ते यदा अंग्रेजी जनाः स्वशासनं स्थापयितुं भिन्न भिन्न अधिनिवेशनं ते कृतवन्तः, तत्रत्य भाषा तत्रत्य संस्कृति तत्सर्वं नाशं कृत्वा स्वसंस्कृतिं स्वभाषां तत्र यदा लैटिन ग्रीक इत्यादि प्रदेशेषु ते कृतवन्तः तद्वत् भारते भवतु। द्वितीयः विषयः, संस्कृत पाठशालाएं आदि जो आर्थिक सहायता से चल रही है उन्हें वह सहायता मिलनी बंद हो जाए। इत्युक्ते यत्र संस्कृत पाठशालाः, संस्कृत ज्ञान परंपरा, संस्कृत माध्यमेन पाठनम् इत्यादि या परंपरा चलती स्म सा परंपरा स्थगिता। पाश्चात्य मूल्यों पर आधारित शिक्षा मिले, अंग्रेजी को महत्व देते हुए अंग्रेजों की शिक्षा पद्धति को यथावत अपनाया जाए। पश्यतु तेन किं भवति, संस्कृत क्षेत्रे ग्रामर ट्रांसलेशन मेथड इति आगतं। तेन ये जीवनकालम् इदानीं संस्कृतं पाठयन्ति ते अपि संस्कृतेन वक्तुं न शक्नुवन्ति, संस्कृतेन शुद्धतया लेखितुं न शक्नुवन्ति। तर्हि तेषां परंपरा वर्धिता भारते। तस्मादेव राष्ट्रीय शिक्षानीतौ अपि संस्कृत विषये, संस्कृत अध्ययन अध्यापन विषये शब्दद्वयं तत्र प्रयुक्तमस्ति। संस्कृतं संस्कृत माध्यमेन इति एकं पॉइंट अस्ति। संस्कृत टू संस्कृत। द्वितीयमस्ति सरलमानक संस्कृतम् इति अस्ति। सरलमानक संस्कृतम् इत्युक्ते सिंपल स्टैंडर्ड संस्कृत इति। एतदपि अत्यन्तं महत्वपूर्णं। तदेव अहम् अभिनन्दनं करोमि भवतां कृते। कारणम् इदानीमपि संस्कृत विश्वविद्यालयेषु वा भवतु, संस्कृत महाविद्यालयेषु वा भवतु, विद्यालयेषु वा भवतु, एतावदेव पूर्णं संस्कृत वातावरणनिर्माणम् इति आशयः। यदा भवतां प्रयासः तत्र अहम् एतद् आदितः पश्यन् अस्मि। तत्र अनुभवकथनं वा भवतु, भवताम् उपस्थापनं वा भवतु, भवतः कार्यक्रमस्य सञ्चालनं वा भवतु, एतत् सर्वम् शुद्धं संस्कृतं श्रुत्वा महान् आनन्दः भवति, महान् प्रमोदः भवति। वस्तुतः एषा परम्परा आसीत् अस्माकं पूर्वं। संस्कृत संभाषणं, संस्कृतमाध्यमेन पाठनम् इति कमपि वक्तव्यम् इति किमपि नासीत्। किसी को ऐसा करो करके बोलना ही नहीं था। ये तो सर्वं वस्तुतः गत 300 वर्षेभ्यः जातं परिवर्तनं, तस्य इदानीम् अस्माभिः परिवर्तनं करणीयं भवति। तर्हि पूर्वं संस्कृतमाध्यमेन पाठनमिति जनाः किञ्चित् आश्चर्यं दर्शयन्ति स्म। इदानीं स कालः परिवर्तितः। संस्कृतसम्भाषण आन्दोलनेन समग्रे भारते इदानीं संस्कृतेन सम्भाषणं, संस्कृतमाध्यमेन पाठनम् इत्यादिकमपि इदानीं किञ्चित् जायमानमस्ति, सर्वत्र दृश्यते। भारतस्य प्रधानमन्त्री वा भवतु, भारतस्य राष्ट्रपतिः वा भवतु, सर्वेपि संस्कृतविषये इदानीं कथयन्तः सन्ति। यदा गतदिवसस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य दीक्षान्तसमारोहे राष्ट्रपतिमहोदयापि संस्कृतस्य महत्त्वं प्रतिपादितवती। तद् राष्ट्रे नवजागरणं भवत्येव, तत्र संशयः न। एवम् अग्निस्फुलिङ्गः प्राप्तः, एकः लघुकणः अग्नेः। यदि स कणः
यदि वयं तद् सम्यक् कुत्रचित् स्थापयित्वा तत्र कृते इन्धनं स्थापयित्वा तद् अग्निकणं वयम् इतोपि समग्र उत्तम अग्निरूपेण वयं तत् परिवर्तनं कारयितुं शक्नुमः। यदि स कणः आगतः स्फुलिङ्गः प्राप्तः, यदि तस्य रक्षणं न करोति तत् स्फुलिङ्गः नष्टः भवति, तदग्रे न भवति। तस्मात् मम भवतां पुरतः एतदस्ति निवेदनम्, इदानीम् एतस्मिन् वर्गे अथवा एतादृश कालांशेन भवद्भिः यत्किमपि संस्कृतं पठितमस्ति भाषारूपेण तस्य निरन्तरम् अभ्यासः करणीयः। निरन्तराभ्यासेनैव तद् अस्माकं मुखे तिष्ठति। मुखे यदि संस्कृतं न, यदा अस्माकम् एकं पालिसि एव अस्ति यत् भाषा इति शब्दस्य कः अर्थः? भाष्यते अनया इति भाषा। या भाषा मुखे अस्ति सा भाषा भवति। यदि मुखे नास्ति चेत् सा कथं भाषा भवति? यदा वयं वदामः तरणं जले, तरणं करोति, तरणाभ्यासः अस्ति, तरणं करोति। तरणं कुत्र करोति? जले करोति। तरणं तु भूमौ न करोति। यदा स्विमिंग कांट लर्न थ्रू करस्पॉन्डेंस कोर्स। आपको स्विमिंग करना है तो आपको नदी में जाना पड़ेगा, तैरना पड़ेगा। आप घर के अंदर बैठकर किताब पढ़कर तैरने के लिए जा नहीं सकते। एवं भाषायाः विषये भी अस्ति। भाषा मुखे, भाषा पुस्तके पठित्वा कोऽपि लाभः नास्ति, मुखे भवेत् भाषा। तर्हि इदानीन्तन छात्राणां पुरतः ये अत्र भवन्ति अत्र भागं स्वीकुर्वन्तः सन्ति, तेभ्यः पुरतः एतदेव मम निवेदनमस्ति, भाषा सर्वदा भवतां मुखे भवतु, मुखे भवतु। अर्थात् तदर्थं श्रमः भवेत्। तदर्थं महान् श्रमः भवति। महता प्रयत्नेन भाषायाः रक्षणं वयं कुर्मः अस्माकं मुखे, अन्यथा विस्मरणं भवति। प्रमाणपत्रं प्राप्नुमः, प्रमाणपत्रेण किमपि न भवति। प्रमाणपत्रम् एक शो मात्रं, केवलं प्रदर्शनमात्रं। यदा निदेशकवर्यस्य हस्ताक्षरेण उत्तरप्रदेश संस्कृतसंस्थानस्य भवन्तः एतत् कोर्स् कृतवन्तः इति एकं प्रमाणपत्रं प्राप्नोति। तस्य महत्त्वम् अस्ति एव, नास्ति इति न। परन्तु तत्र तस्य महत्त्वस्य पूर्णता कुत्र भवेत्? तस्य महत्त्वस्य पूर्णता भाषा भवतां मुखे यदा भवति, भवन्तः सर्वदा तद् वदन्ति, तदा तस्य पूर्णता भवति। सा पूर्णता अत्यन्तं महत्त्वपूर्णा अस्ति। तर्हि अयं कालः पुनः संस्कृतस्य कालः आगतः, भारतीयज्ञानपरम्परायाः कालः आगतः। वयं संस्कृतं पठितुं स्वयम् अत्र आगताः। तदेव अहं मम प्रथमवाक्यं भवन्तः स्मरन्तु, वयं भाग्यवन्तः। कारणं सुवर्णस्य सुगन्ध इव। अयं कालः सुवर्णः कालः। अयं कालः भारतस्य विकासस्य कालः। इदानीं वयं 2047 मध्ये भारतं कथं स्यात्, स्वतन्त्रतायाः शतवर्षकालपर्यन्तं भारतं कीदृशं स्यात् इति वयं सङ्कल्पं कुर्मः। तत्र संस्कृतस्य कीदृशं स्थानं भवेत् इति अस्माभिः निर्धारणीयम्। तत्र निर्धारणम् अस्माकं हस्ते तद्भवति इदानीम्। अर्थात् यदा इदानीम् अग्रे नीतिविशारदाः नीतिं तत्र रचितवन्तः, शिक्षानीतिः आगता, समग्रवातावरणं निर्मितं भारते। एतस्य वातावरणस्य अनुसारम् इदानीम् अस्माकं कार्यम् अपेक्षितं भवति अग्रिमकाले। तर्हि एकैकः संस्कृतछात्रः, एकैकस्य संस्कृतछात्रस्य एतद् दायित्वं भवति, अधिकाधिकं जनाः संस्कृतं पठेयुः, अधिकाधिकजनानां मुखेभ्यः संस्कृतम् आगच्छेयुः। संस्कृतम् अस्माकं जीवस्पन्दः भवेत्। संस्कृतमिति अस्माकं जीवनस्य स्पन्दः भवेत्। अस्माकं रक्तस्य कणे कणे एषा इच्छा सुदृढा भवेत्। तदर्थं वयं प्रयत्नरताः भवेम। अहं सर्वेभ्यः भवद्भ्यः अभिनन्दनं करोमि, कारणं भवन्तः स्वयमेव अत्र संस्कृतं पठितुम् आगताः। भगवदिच्छा एषा, कालस्य इच्छा एषा, कालस्य आवश्यकता एषा।
तर्हि भवद्भ्यः सर्वेभ्यः शुभकामनाः अभिनन्दनानि। वयं मिलित्वा यदा अस्माकं वेदमन्त्रेषु वदति सङ्गच्छध्वं संवदध्वं, वयं मिलित्वा संस्कृतरक्षणाय संस्कृतप्रचाराय तेन द्वारा भारतीय ज्ञानपरम्परायाः रक्षणाय भारतस्य विश्वगुरुत्वसम्पादनाय वयं कार्यरताः भवेम। धन्यवादः। जयतु संस्कृतं, जयतु भारत। भूरिशः धन्यवादाः। महोदयानां वचांसि श्रुत्वा वयं सर्वे कृत्य स्मः। मम पक्षतः प्रणमामि महोदयान्। इदानीम् अग्रे धन्यवाद ज्ञापनाय अहं पूजा भगिनीम् आह्वयामि यत् धन्यवाद ज्ञापनं करोतु इति। अस्तु, धन्यवादः भगिनी। सर्वेभ्यः नमस्कारः। अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य कश्चित् समुपासकः अस्मन्मध्ये समागतः। तावदहं महर्षि पाणिनि संस्कृत एवं वैदिक वेद विद्यालयस्य कुलपतिः अस्माकं मार्गदर्शनं कृतवन्तः। तस्मै महोदय संस्कृत समुपासकाय डॉक्टर विजय कुमार मीनन महोदयाय हार्दं धन्यवादं विज्ञापयामि। अस्सत्रस्य प्रेरणादायक अस्मत् संरक्षकाय मान्य निदेशकाय हार्दं धन्यवादं। संस्थानेन सञ्चालितायाः समग्र संभाषण योजनायाः या परिवीक्षणं करोति तस्यै योजना सर्वेक्षिकायै डॉक्टर चंद्रकला शाक्या महोदयाय हार्दं धन्यवादं विज्ञापयामि। समग्र प्रशिक्षणं येषां नेतृत्वे सम्पद्यते तादृशा प्रशिक्षण प्रमुखाय सुदिष्ट कुमार मिश्र महाभागाय हार्दं धन्यवादं विज्ञापयामि। योजना समन्वयने, कक्षा प्रबंधने, प्रशिक्षक प्रबंधने च निरन्तरं निरतानां प्रशिक्षण समन्वयकानां श्री धीरज मैथाणी महोदयानां सममेव समन्वयकोः श्री दिव्यरंजन महोदय श्री राधा शर्मा इत्यनयोः धन्यवादं करोमि। सत्र संचालने सहकृतवतोः संस्थानस्य प्रशिक्षकयोः गोपालकृष्ण मिश्र महोदयाय निधि भगिन्याय अति धन्यवादं विज्ञापयामि। कार्यक्रमे मंगलाचरणं, संस्थान गीतिका, प्रतिभा प्रदर्शनम् इति एतेषु भागं ग्रहणं कृतवन्तः तेभ्यः शिक्षार्थिनः अपि अत्र उपस्थितानां योजनायाः अस्याः प्राणभूतानां शिक्षार्थिभ्यः अन्येभ्यः उपस्थितेभ्यः सामाजिक संस्कृत अनुरागिभ्यः च हार्दं धन्यवादं विज्ञापयामि। सादरं सर्वेभ्यः धन्यवादः। पुनः एकवारं पुनः धन्यवादः। सादरं नमस्कारः। धन्यवादः पूजा भगिनी। इदानीं वयं सर्वे कार्यक्रमस्य समापनं कुर्मः शान्तिमन्त्रम् उक्त्वा। अतः शान्तिमन्त्रं वक्तुम् अहं सविता भगिनीम् आह्वयामि यत् शान्तिमन्त्रम् उक्त्वा अस्य कार्यक्रमस्य समापनं करोतु। सविता भगिनी अस्ति वा? नास्ति तर्हि अन्यः कोऽपि अहं महोदय। आमाम्। धन्यवादः। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी। सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जला गतिकारा। छल छल कल कल प्रवहतु दिशि दिशि पावन संस्कृत धारा। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखमाप्नुयात्। ओम शान्तिः शान्तिः शान्तिः।
सर्वेभ्यो नमो नमः। वयं सर्वे जपामः। नमो नमः सर्वे वयो नमो नमः सर्वेभ्यो नमो नमः। जय श्री राम, जय हनुमान, जय श्री राम।